नमः नाभिं पूजयामि। ॐ मणिकण्ठाय नमः उदरं पूजयामि। ॐ विष्णुतनयाय नमः वक्षस्थलं पूजयामि। ॐ शिवपुत्राय नमः पार्श्वं पूजयामि। ॐ हरिहरपुत्राय नमः हृदयं पूजयामि। ॐ त्रिनेत्राय नमः कण्ठं पूजयामि। ॐ ओङ्काररूपाय नमः स्तनौ पूजयामि। ॐ वरदहस्ताय नमः हस्तान् पूजयामि। ॐ भीमाय नमः बाहुं पूजयामि। ॐ तेजस्विने नमः मुखं पूजयामि। ॐ अष्टमूर्तये नमः दन्तान् पूजयामि। ॐ शुभवीक्षणाय नमः नेत्रे पूजयामि। ॐ कोमलाङ्गाय नमः कर्णौ पूजयामि। ॐ पापविनाशाय नमः ललाटं पूजयामि। ॐ शत्रुनाशाय नमः नासिकं पूजयामि। ॐ पुत्रलाभाय नमः चुम्बकं पूजयामि। ॐ गजाधिपाय नमः अश्वौ पूजयामि। ॐ गजरात्मजाय नमः कण्ठस्थलं पूजयामि। ॐ गणेशपूजाय नमः गजान् पूजयामि। ॐ चिद्रूपाय नमः शिरसान् पूजयामि। ॐ सर्वेश्वराय नमः सर्वाङ्गानि पूजयामि। शरणमय्यप्पा। ॐ महाद्युताय नमः। ॐ गणाध्यक्षाय नमः। ॐ महागणगुणाय नमः। ॐ अग्रगण्याय नमः। ॐ ऋग्वेदरूपिणेत्राय नमः। ॐ उत्पलाकाराय नमः। ॐ कालान्तकाय नमः। ॐ कुशभूषकाय नमः। ॐ कलरपुष्पप्रियाय नमः। ॐ मदनाय नमः। ॐ माधवसुताय नमः। ॐ मन्दारपुष्पप्रियाय नमः। ॐ महादरसाय नमः। ॐ वीरशास्त्रे नमः। ॐ महासर्पविभूषणाय नमः। ॐ महाशूराय नमः। ॐ महाधीराय नमः। ॐ महापापविनाशकाय नमः। ॐ दुष्टशान्ताय नमः। ॐ शास्त्रे नमः। ॐ शिक्षरक्षणविषिताय नमः। ॐ राजराजाय नमः। ॐ राजशेखराय नमः। ॐ राजसूतमाय नमः। ॐ मन्दिरेशाय नमः। ॐ वरदये नमः। ॐ वरदाय नमः। ॐ वायुवाहनाय नमः। ॐ वज्राय नमः। ॐ विष्णुपुत्राय नमः। ॐ खड्गपाणये नमः। ॐ बलोद्यताय नमः। ॐ त्रिलोकज्ञानाय नमः। ॐ अतिबलाय नमः। ॐ कस्तूरितिलकाञ्चिताय नमः। ॐ पुष्कराय नमः। ॐ पूर्णधवलाय नमः। ॐ पूर्णदेशाय नमः। ॐ पुष्पालाय नमः। ॐ हेमवचनाय नमः। ॐ कलरवाय नमः। ॐ क्रीडाभूषणाय नमः। ॐ न्यायाय नमः। ॐ कवचिने नमः। ॐ करिणमयाय नमः। ॐ काण्डेश्वरे नमः। ॐ तर्पणप्रियाय नमः। ॐ कामरूपाय नमः। ॐ नव्यधन्याय नमः। ॐ सत्सन्तापविनाशकाय नमः। ॐ व्याघ्रचर्मधराय नमः। ॐ शूलिने नमः। ॐ कृपालाय नमः। ॐ वेणुवदनाय नमः। ॐ कम्बुकण्ठाय नमः। ॐ कलरवाय नमः। ॐ किरीटाभूषिताय नमः। ॐ दुर्घटिते नमः। ॐ वीरनिलयाय नमः। ॐ वीराय नमः। ॐ वीरेन्द्रवन्दिताय नमः। ॐ विश्वरूपाय नमः। ॐ वीरपतये नमः। ॐ वीराय नमः। ॐ महारूपाय नमः।